गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले डमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तमत्रिवरदं भुजषट्कयुक्तम्। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषटाकर्षयाकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधीन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषटाकर्षयाकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधीन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय। सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषटाकर्षयाकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधीन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषटाकर्षयाकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधीन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय। ॐ भवबन्धविमोचनाय। आं असाध्यसाधनाय। ह्रीं सर्वविभूतिदाय। क्रौं असाध्याकर्षणाय। ऐं वाक्प्रदाय। क्लीं जगत्त्रयवशीकरणाय। सौः सर्वमनःक्षोभनाय। श्रीं महासम्पत्प्रदाय। ग्लौं भूमण्डलाधिपत्यप्रदाय। द्रां चिरञ्जीविने। वषट् वशीकुरु वशीकुरु। वौषटाकर्षयाकर्षय। हुं विद्वेषय विद्वेषय। फट् उच्चाटय उच्चाटय। ठः ठः स्तम्भय स्तम्भय। खें खें मारय मारय। नमः सम्पन्नय सम्पन्नय। स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि। ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय। सर्वयन्त्रस्वरूपाय। सर्वतन्त्रस्वरूपाय। सर्वपल्लवस्वरूपाय। ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय। स्मरणमात्रसन्तुष्टाय। महाभयनिवारणाय। महाज्ञानप्रदाय। चिदानन्दात्मने। बालोन्मत्तपिशाचवेषाय। महायोगिने अवधूताय। अनसूयानन्दवर्धनाय अत्रिपुत्राय। ॐ भवबन्धविमोचनाय। आं असाध्यसाधनाय। ह्रीं सर्वविभूतिदाय। क्रौं असाध्याकर्षणाय। ऐं वाक्प्रदाय। क्लीं जगत्त्रयवशीकरणाय। सौः सर्वमनःक्षोभनाय। श्रीं महासम्पत्प्रदाय। ग्लौं भूमण्डलाधिपत्यप्रदाय। द्रां चिरञ्जीविने। वषट् वशीकुरु वशीकुरु। वौषटाकर्षयाकर्षय। हुं विद्वेषय विद्वेषय। फट् उच्चाटय उच्चाटय। ठः ठः स्तम्भय स्तम्भय। खें खें मारय मारय। नमः सम्पन्नय सम्पन्नय। स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि। ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय। सर्वयन्त्रस्वरूपाय। सर्वतन्त्रस्वरूपाय। सर्वपल्लवस्वरूपाय। ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय। स्मरणमात्रसन्तुष्टाय। महाभयनिवारणाय। महाज्ञानप्रदाय। चिदानन्दात्मने। बालोन्मत्तपिशाचवेषाय। महायोगिने अवधूताय। अनसूयानन्दवर्धनाय अत्रिपुत्राय। ॐ भवबन्धविमोचनाय। आं असाध्यसाधनाय। ह्रीं सर्वविभूतिदाय। क्रौं असाध्याकर्षणाय। ऐं वाक्प्रदाय। क्लीं जगत्त्रयवशीकरणाय। सौः सर्वमनःक्षोभनाय। श्रीं महासम्पत्प्रदाय। ग्लौं भूमण्डलाधिपत्यप्रदाय। द्रां चिरञ्जीविने। वषट् वशीकुरु वशीकुरु। वौषटाकर्षयाकर्षय। हुं विद्वेषय विद्वेषय। फट् उच्चाटय उच्चाटय। ठः ठः स्तम्भय स्तम्भय। खें खें मारय मारय। नमः सम्पन्नय सम्पन्नय। स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि। ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने। वषट् वशीकुरु वशीकुरु। वौषटाकर्षयाकर्षय। हुं विद्वेषय विद्वेषय। फट् उच्चाटय उच्चाटय। ठः ठः स्तम्भय स्तम्भय। खें खें मारय मारय। नमः सम्पन्नय सम्पन्नय। स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि। ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने। वषट् वशीकुरु वशीकुरु। वौषटाकर्षयाकर्षय। हुं विद्वेषय विद्वेषय। फट् उच्चाटय उच्चाटय। ठः ठः स्तम्भय स्तम्भय। खें खें मारय मारय। नमः सम्पन्नय सम्पन्नय। स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषटाकर्षयाकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा। ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषटाकर्षयाकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय। परमन्त्र परयन्त्र परतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय। व्याधीन् विनाशय विनाशय। दुःखं हर हर। दारिद्र्यं विद्रावय विद्रावय। देहं पोषय पोषय। चित्तं तोषय तोषय। सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय। सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा।